भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च क्रधरम् देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् स्वानने नारसिंहम् च पावके जलकायिनम् जलमद्येव वराहं च पर्वते रघुवन्दनम् गमने वामनं चैव सर्वकालेषु माधवम् सोडसहितानि नामानि प्रातरन्ताय पठेत् सर्वपापविदुर्मुक्तो विष्णु लोके महीयते औषधे चिन्तये द्विघ्नं भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च कृधरं देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर सङ्कटे मदुसूदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमद्येव पर्वते रघुवन्दनम् गमने वामनम् चैव सर्वकालेषु माधवम् षोडशतानि नामानि प्रातन्ताय पठेत् सर्वपापविनुर्मुक्त विष्णु लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मदुसौदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमद्येव राहम् च पर्वते रघुनन्दनम् गमने वामनम् चैव वा, सर्वकारेषु माधवम् सोडसहितानि नामानि प्रातरन्ताय पठेत् सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् बोधने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मदुसूदनम् कानने नगरसिंहं च पावके जलसायिनम् जलमध्येव राहं च पर्वते रघुवन्दनं गमने वामनं चैव वा सर्वकाले माधवम् सोडसैतानि मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च देवं प्रवासे च प्रजापतिम् नारायणं तनुत्याये श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसमुदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव राहम् च पर्वते रघुवन्दनम् गमने वामनम् चैव सर्वकालेषु बोधवम् षोडशतानि नामानि प्रातरन्ताय पठे सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनादनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहं च पावके जलसायिनम् जलभद्येव रामं च पर्वते रघुवन्दनं गमने वामनं चैव सर्वकारेषु माधवम् षोडसैतानि नाम औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसमुदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव राहम् च पर्वते रघुनन्दनम् गमने वामनम् चैव वा, सर्वकालेषु माधवम् सोडसहितानि विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्मेश्वरगोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव रामम् च पर्वते रघुनन्दनम् गमने वामनम् चैव सर्वकारेषु माधवम् सोडसहितानि नामानि प्रातरन्ताय पटे सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव राहम् च पर्वते रघुनन्दनम् गमने वामनम् चैव सर्वकालेषु माधवम् षोडशतानि नामानि प्रातन्ताय पठेत् सर्वपापविनुर्मुक्तु विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च क्रधरं देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहम् च पावके जलसायिनम् जलभज्येव रामम् च पर्वते रघुवन्दनम् गमने वामनम् चैव सर्वकालेषु माधवम् सोडसहितानि रामानि प्रातन्ताय पठेत् विष्णु लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर सङ्कटे मधुसूदनम् कानने च पावके जलसायिनम् जलमध्येव रामम् च पर्वते रघुनन्दनम् गमने वामनम् चैव सर्वकारेषु माधवम् सोडसहितानि रामानि प्रातरुन्त्राय पटे सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च क्रधरं देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मदसमुदनम् कानने नारसिंहं च पावके जलसायिनम् जलमध्येव च पर्वते रघुवन्दनं गमने वामनं चैव सर्वकालेषु माधवम् षोडश लोके औषधे चिन्तये द्विघ्नं भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च क्रधरं देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव राहम् च पर्वते रघुनन्दनम् गमने वामनम् चैव वा, सर्वकालेषु माधवम् सोडसहितानि नामानि प्रातरन्ताय पठेत् सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च देवं प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मदुसमुदनम् कानने नगरसिंहं च पावके जलसायिनम् जलमध्येव रामं च पर्वते गमने चैव माधवम् मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च क्रधरं देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मदुसमुदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव राहम् च पर्वते रघुनन्दनम् गमने वामनम् चैव सर्वकालेषु माधवम् सोडसहितानि नामानि प्रातरन्ताय पठेत् सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मदुसमुदनम् कानने नारसिंहं च पावके जलसायिनम् जलभज्येव रामं च पर्वते रघुवन्दनम् गमने वामनं चैव सर्वकारेषु माधवम् षोडश विष्णु लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसमुदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव राहम् च पर्वते रघुनन्दनम् गमने वामनं चैव सर्वकालेषु माधवम् नामानि प्रातरन्ताय सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च कृधरं देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहं च पावके जलसायिनम् जलमध्येव रामं च पर्वते गमने चैव सर्वकालेषु माधवम् पापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसमुदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव राहं च पर्वते रघुनन्दनम् गमने वामनं चैव सर्वकालेषु माधवम् सोडसहितानि रामानि प्रातरन्ताय पटे सर्वपापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च दनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च देवं प्रवासे च प्रजापतिम् नारायणं दनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव रामम् च पर्वते रघुवन्दनम् गमने वामनम् चैव सर्वकालेषु माधवम् सोडसहितानि रामानि प्रातरुन्ताय पापविनुर्मुक्तो विष्णो लोके महीयते औषधे चिन्तये द्विघ्नम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे च क्रधरम् देवम् प्रवासे च प्रजापतिम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वस्नेश्वर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहम् च पावके जलसायिनम् जलमध्येव रामम् च पर्वते रघुनन्दनम् गमने वामनम् चैव वा सर्वकारेषु माधवम् सोडसहितानि नामानि प्रातरन्थाय पठेत् सर्वपापविनुर्मुक्तो विष्णो लोके महीयते